ओम नमो नारायण अष्टाक्षर महात्म्यं। श्री शुक उवाच किं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः। व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मंत्राणां मंत्रमुत्तमं यं जपन्मुच्यते मृत्यो जन्म संसार बंधनात्। हृत्पुंडरीकमध्यस्थं शंखचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्जा जपं द्विजः। एकान्ते निर्जनस्थाने वैष्णवगृहे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै। अष्टाक्षरस्य मन्त्रस्य ऋषि नारायणः स्वयं छन्दश्च देवी गायत्री परमात्मा च देवता। शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते। राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते। णाकारं अञ्जनाभं तु यकारं बहुवर्णकम्। ओम नमो नारायणेति मंत्रः सर्वार्थ साधकः भक्तानां जपतान्तात् स्वर्ग मोक्ष फलप्रदः। वेदानां प्रणवेनैष सिद्धो मंत्रः सनातनः सर्व पापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः। एनमष्टाक्षरं मंत्रं जपन् नारायणं स्मरेत् संध्यावसाने सततं सर्व पापः प्रमुच्यते। एष एव परो मंत्र एष एव परम तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः। सर्ववेद रहस्येभ्य सार एष समुद्रतः। विष्णूनां वैष्णवानां हि हिताय मनुजां पुरा। एवं ज्ञात्वा ततो विप्रो अष्टाक्षरमिमं स्मरेत्। स्नात्वा शुचिः शुचो देशे जपेत् पाप विशुद्धये। जपे दाने च होमे च गमने ध्यान पर्वसु। जपे नारायणं मंत्रं कर्म पूर्वे परे तथा। जपे सहस्रं नियुतं शुचिर्भूत्वा समाहितः। मासी मासी तु द्वादश्यां विष्णु भक्तो द्विजोत्तमः। स्नात्वा शुचिर्जपेजस्तु नमो नारायणं सतं। स गच्छेत् परमं देवं नारायणं नामयम्। गन्धपुष्पादिभिर्विष्णु मने नाराधियो जपेत्। महापातकयुक्तोऽपि मुच्यते नात्र संशयः। हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्व पाप विशुद्धात्मा स गच्छेत् परमां गतिं। प्रथमेन तु लक्षणेन आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्षेण मनुसिद्धिमवाप्नुयात्। तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात्। चतुर्थेन तु लक्ष्येण हरे सामीप्यवाप्नुयात्। पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात्। तथा षष्ठेन लक्ष्येण भवेद्विष्णो स्थिरा मतिः। सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते। अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति। स्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः। एतत् सिद्धिकरं मंत्र मष्टाक्षरमतन्द्रितः। दुःस्वप्न प्रासुर पैशाचा उग्रा ब्रह्म राक्षसः जापिनं नोपसर्पन्ति चौरशूद्रादयस्तथा। एकाग्रमनसा व्याघ्रो विष्णु भक्तो दृढवतः। जपे नारायणं मंत्र मेत मृत्यु भयापहम्। मंत्राणां परमो मंत्रो देवतानां च दैवतम्। गुह्यानां परमं गुह्य ओंकारादक्षराष्टकम्। आयुष्यं धनपुत्राक्ष पशून् विद्यामहद्यशः। धर्मार्थ काम मोक्षाक्ष लभते च जपन्नरः। एतत् सत्यं च धम्रयं च वेद श्रुति निदर्शनात्। एतत् सिद्धिकरं नृणां मंत्र रूपं न संशयः। ऋषयः पितरो देवाः सिद्धास्तौ राक्षसः। एतदेव परं जपत्वा परां सिद्धिमितो गतः। ज्ञात्वा यस्त्वान्मतः कालं शास्त्रान्तरविधानतः। अंतकाले जपन्नेति तदीक्षणो परमं पदं। नारायणाय इत्यमेव सत्यं संसार घोरभिः संहरणाय मंत्रः। शृण्वन्तु भव्यमतयो मुदितास्तवरागा। उच्चे स्त्रामुपदिशाम्य हमूर्धबाहु भूत्वोर्धबाहुरद्याहं सत्यपूर्वं रविभ्यहं।
हे पुत्र शिष्या शृणुत न मंत्रोष्टाक्षत परः सत्यम सत्यम पुनः सत्य मुक्षिप्त भुज मुच्यते वेदच्छात्रम परम नास्ति न देव केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य न पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येत सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथास्य विधिया प्रोक्ता मया भजनार्दनम् अष्टाक्षरमिमं मंत्रं सर्व दुःख निवासनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्ससि इदं स्तवं व्यासमुखास्तु निस्सतं संध्यास्त्रये पुरुषां पठन्ति ते धौत पाण्डुर्पटा युवराज हंसः संसार सागरं पेत भयास्तरन्ति। श्रीशुक उवाच किं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः। व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मंत्राणां मंत्रमुत्तमं यं जपन्मुच्यते मृत्यो जन्म संसार बन्धनात् हृत्पुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्जा जपं द्विजः एकान्ते निर्जनस्थाने वैष्णवगृहे वा जलान्तिके जपे दष्टाक्षरं मंत्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मंत्रस्य ऋषि नारायणः स्वयं छन्दश्च देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारमञ्जनाभं तु यकारं बहुवर्णकम् ओम नमो नारायणेति मंत्रः सर्वार्थसाधकः भक्तानां जपतान्तात् स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैष सिद्धो मंत्रः सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मंत्रं जपन् नारायणं स्मरेत् संध्यावसाने सततं सर्वपापः प्रमुच्यते एष एव परो मंत्र एष एव परम तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेद रहस्येभ्य सार एष समुद्रतः विष्णूनां वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो अष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचोदेशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यान पर्वसु जपे नारायणं मंत्रं कर्म पूर्वे परे तथा जपे सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासी मासी तु द्वादश्यां विष्णु भक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेजस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणं नामयं गन्धपुष्पादिभिर्विष्णु मने नाराधियो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्षणेन आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यवाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णो स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वधर्म समायुक्तो जपं कुर्यादिजोत्तमः एतत् सिद्धिकरं मंत्र मष्टाक्षरमतन्द्रितः दुःस्वप्न प्रासुर पैशाचा उग्रा ब्रह्म राक्षसः जापिनं नोपसर्पन्ति चौरशूद्रादयस्तथा एकाग्रमनसा व्याघ्रो विष्णु भक्तो दृढवतः जपे नारायणं मंत्र मेत मृत्यु भयापहं मंत्राणां परमो मंत्रो देवतानां च दैवतं गुह्यानां परमं गुह्य ओंकारादक्षराष्टकम् आयुष्यं धनपुत्राक्ष पशून् विद्या महद्यशः धर्मार्थ काम मोक्षाक्ष लभते च जपन्नरः एतत् सत्यं च धम्रयम्
च वेदश्रुति निदर्शनात् एतत् सिद्धिकरं नृणां मन्त्ररूपं न संशयः। ऋषयः पितरो देवाः सिद्धास्तौ सुरराक्षसः एतदेव परं जपत्वा परां सिद्धिमितो गतः ज्ञात्वा यस्त्वान्मतः कालं शास्त्रान्तरविधानतः अन्तकाले जपन्नेति तदीक्षणो परमं पदं नारायणायमम् इत्यमेव सत्यं संसारघोरविसंहरणाय मन्त्रः। शृण्वन्तु भव्यमतयो मुदितास्तवरागा उच्चे स्त्रामुपदिशाम्य हमूर्धबाहु भूत्वोर्धबाहुरद्याहं सत्यपूर्वं रविव्यहम्। हे पुत्र शिष्या शृणुत न मंत्रोष्टाक्षत्परः सत्यं सत्यं पुनः सत्य मुक्षिप्त भुजमुच्यते वेदच्छात्रं परं नास्ति न देव केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य न पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येत सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथास्य विधिया प्रोक्ता मया भजनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखनिवासनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्ससि इदं स्तवं व्यासमुखास्तु निस्सतं संध्यास्त्रये पुरुषां पठन्ति ते धौतपाण्डुर्पटा युवराजहंसः संसारसागरं पेत भयास्तरन्ति। श्रीशुक उवाच किं जपन्मुच्यते तात सततं विष्णुतत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः। व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमं यं जपन्मुच्यते मृत्यो जन्म संसार बन्धनात् हृत्पुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्जा जपं द्विजः एकान्ते निर्जनस्थाने वैष्णवगृहे वा जलान्तिके जपे दष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषि नारायणः स्वयं छन्दश्च देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारं अंजनाभं तु यकारं बहुवर्णकम् ओम नमो नारायणेति मंत्रः सर्वार्थसाधकः भक्तानां जपतान्तात् स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैष सिद्धो मंत्रः सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन् नारायणं स्मरेत् संध्यावसाने सततं सर्वपापः प्रमुच्यते एष एव परो मंत्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेद रहस्येभ्य सार एष समुद्रतः विष्णूनां वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो अष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचोदेशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यान पर्वसु जपे नारायणं मन्त्रं कर्म पूर्वे परे तथा जपे सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासी मासी तु द्वादश्यां विष्णु भक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणं नामयं गन्धपुष्पादिभिर्विष्णु मने नाराधियो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्षणेन आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यवाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद्धिषणो स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति
स्वधर्म समायुक्तो जपम कुर्यादिजोत्तमः एतत् सिद्धिकरं मंत्र मष्टाक्षरमतन्द्रितः दुःस्वप्न प्रासुर पैसाचा उग्रा ब्रह्म राक्षसः जापिनं नोपसर्पन्ति चौर शुद्रादियस्तथा एकाग्र मनसा व्याघ्रो विष्णु भक्तो दृढ़वतः जपे नारायणं मंत्र मेत मृत्यु भयापहम मंत्राणां परमो मंत्रो देवतानां च दैवतम् गुह्यानां परमं गुह्य ओंकारादक्षराष्टकम् आयुष्यं धनपुत्राक्ष पशून् विद्या महद्यशः धर्मार्थ काम मोक्षाक्ष लभते च जपन् नरः एतत् सत्यं च धम्रयं च वेद श्रुति निदर्शनात् एतत् सिद्धिकरं नृणां मंत्र रूपं न संशयः ऋषिः पितरो देवाः सिद्धास्तो सुरराक्षसः एतदेव परं जपत्वा परां सिद्धिमितो गतः ज्ञात्वा यस्त्वान्मतः कालं शास्त्रांतर विधानतः अंतकाले जपन्नेति तदीक्षणो परमं पदं नारायणायमम् इत्यमेव सत्यं संसार घोरविष संहरणाय मंत्रः शृण्वन्तु भव्यमतयो मुदितास्तवरागा उच्चे स्त्रामुपदिशाम्य हमूर्धबाहु भूत्वोर्धबाहुरद्याहं सत्यपूर्वं रविभ्यहम् हे पुत्र शिष्या शृणुत न मंत्रोष्टाक्षत्परः सत्यं सत्यं पुनः सत्य मुक्षिप्त भुजमुच्यते वेदच्छात्रं परं नास्ति न देव केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य न पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येत सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथास्य विधिया प्रोक्ता मया भजनार्दनम् अष्टाक्षरमिमं मंत्रं सर्व दुःख निवासनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्ससि इदं स्तवं व्यासमुखास्तु निस्सतं संध्यास्त्रये पुरुषां पठन्ति ते धौत पाण्डुर्पटा युवराजहंसः संसार सागरं पेत भयास्तरन्ति श्रीशुक उवाच किं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मंत्राणां मंत्रमुत्तमम् यं जपन्मुच्यते मृत्यो जन्म संसार बन्धनात् हृत्पुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्जा जपं द्विजः एकान्ते निर्जनस्थाने वैष्णवग्रे वा जलान्तिके जपे दष्टाक्षरं मंत्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मंत्रस्य ऋषि नारायणः स्वयं छन्दश्च देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारं अंजनाभं तु यकारं बहुवर्णकम् ओम नमो नारायणेति मंत्रः सर्वार्थसाधकः भक्तानां जपतान्तात् स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैष सिद्धो मंत्रः सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मंत्रं जपन् नारायणं स्मरेत् संध्यावसाने सततं सर्वपापः प्रमुच्यते एष एव परो मंत्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेद रहस्येभ्य सार एष समुद्रतः विष्णूनां वैष्णवानां हि हितायः मनुजां पुरा एवं ज्ञात्वा ततो विप्रो अष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यान पर्वसु जपे नारायणं मंत्रं कर्म पूर्वे परे तथा जपे सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासी मासी तु द्वादश्यां विष्णु भक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेजस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणं नामयं गन्धपुष्पादिभिर्विष्णु मने नाराधियो जपेत् महापातकयुक्तोऽपि
मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्व पाप विशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्षणेन आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यवाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद्धिषणो स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वस्वधर्म समायुक्तो जपं कुर्यादिजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतन्द्रितः दुःस्वप्न प्रासुर पैशाचा उग्रा ब्रह्म राक्षसः जापिनं नोपसर्पन्ति चौरशूद्रादयस्तथा एकाग्रमनसा व्याघ्रो विष्णुभक्तो दृढवतः जपे नारायणं मन्त्र मेत मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतं गुह्यानां परमं गुह्य ओंकारादक्षराष्टकम् आयुष्यं धनपुत्राक्ष पशून् विद्या महद्यशः धर्मार्थ काम मोक्षाक्ष लभते च जपन्नरः एतत् सत्यं च धम्रयं च वेद श्रुति निदर्शनात् एतत् सिद्धिकरं नृणां मन्त्ररूपं न संशयः ऋषिः पितरो देवाः सिद्धास्तौ सुरराक्षसः एतदेव परं जपत्वा परां सिद्धिमितो गतः ज्ञात्वा यस्त्वान्मतः कालं शास्त्रान्तरविधानतः अन्तकाले जपन्नेति तदीक्षणो परमं पदं नारायणायमम् इत्यमेव सत्यं संसारघोरभिः संहरणाय मन्त्रः शृण्वन्तु भव्यमतयो मुदितास्तवरागा उच्चे स्त्रामुपदिशाम्य हमूर्धबाहु भूत्वोर्धबाहुरद्याहं सत्यपूर्वं रविभ्यहम् हे पुत्र शिष्या शृणुत न मन्त्रोष्टाक्षत्परः सत्यं सत्यं पुनः सत्य मुक्षिप्त भुजमुच्यते वेदच्छात्रं परं नास्ति न देव केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य न पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथाश्च विधिया प्रोक्ता मया भजनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखनिवासनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्ससि इदं स्तवं व्यासमुखास्तु निस्सतं संध्यास्त्रये पुरुषां पठन्ति ते धौतपाण्डुर्पटा युवराजहंसः संसारसागरं पेत भयास्तरन्ति श्रीशुक उवाच किं जपन्मुच्यते तात सततं विष्णुतत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मृत्यो जन्म संसार बन्धनात् हृत्पुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्जा जपं द्विजः एकान्ते निर्जनस्थाने वैष्णवगृहे वा जलान्तिके जपे दष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषि नारायणः स्वयं छन्दश्च देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारं अञ्जनाभं तु यकारं बहुवर्णकम् ओम नमो नारायणेति मंत्रः सर्वार्थसाधकः भक्तानां जपतान्तात् स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैष सिद्धो मन्त्रः सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन् नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापः प्रमुच्यते एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेद रहस्येभ्य सार एष समुद्रतः विष्णूनां वैष्णवानां हि हितायः मनुजां पुरा
एवं ज्ञात्वा ततो विप्रो अष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यान पर्वसु जपे नारायणं मंत्रं कर्म पूर्वे परे तथा जपे सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासी मासी तु द्वादश्यां विष्णु भक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेजस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणं नामयं गन्धपुष्पादिभिर्विष्णु मने नाराधियो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्षणेन आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यवाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद्विष्णो स्थिरामतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वधर्म समायुक्तो जपं कुर्याद्विजोत्तमः एतत् सिद्धिकरं मंत्र मष्टाक्षरमतन्द्रितः दुःस्वप्न प्रासुर पैशाचा उग्रा ब्रह्म राक्षसः जापिनं नोपसर्पन्ति चौरशूद्रादयस्तथा एकाग्रमनसा व्याघ्रो विष्णु भक्तो दृढवतः जपे नारायणं मंत्र मेत मृत्यु भयापहम् मंत्राणां परमो मंत्रो देवतानां च दैवतं गुह्यानां परमं गुह्य ओंकारादक्षराष्टकम् आयुष्यं धनपुत्राक्ष पशून् विद्या महद्यशः धर्मार्थ काम मोक्षाक्ष लभते च जपन्नरः एतत् सत्यं च धम्रयं च वेद श्रुति निदर्शनात् एतत् सिद्धिकरं नृणां मंत्र रूपं न संशयः ऋषिः पितरो देवाः सिद्धास्तौ राक्षसः एतदेव परं जपत्वा परां सिद्धिमितो गतः ज्ञात्वा यस्त्वान्मतः कालं शास्त्रान्तरविधानतः अंतकाले जपन्नेति तदीक्षणो परमं पदं नारायणायमम् इत्यमेव सत्यं संसार घोरभिः संहरणाय मंत्रः शृण्वन्तु भव्यमतयो मुदितास्तवरागा उच्चे स्त्रामुपदिशाम्य हमूर्धबाहु भूत्वोर्धबाहुरद्याहं सत्यपूर्वं रविव्यहम् हे पुत्र शिष्या शृणुत न मंत्रोष्टाक्षत्परः सत्यं सत्यं पुनः सत्य मुक्षिप्त भुजमुच्यते वेदच्छात्रं परं नास्ति न देव केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य न पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येत सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथास्य विधिया प्रोक्ता मया भजनार्दनम् अष्टाक्षरमिमं मंत्रं सर्वदुःखनिवासनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्ससि इदं स्तवं व्यासमुखास्तु निस्सतं संध्यास्त्रये पुरुषां पठन्ति ते धौत पाण्डुर्पटा युवराजहंसः संसार सागरं पेत भयास्तरन्ति इति श्री नरसिंह पुराणे अष्टाक्षर महात्म्यं संपूर्णम्।